गुरुकवचम्। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां पटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसितां गोमां दिशि रक्षतु सर्वदा आग्नेयां च रुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा संहार भैरवः पायादिशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। रामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः। पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशून् श्वान् गजांस्तथा। महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। इति गुरुकवचम्।